ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ द्वाविंशतितमोऽध्यायः। मैत्रेय उवाच एवमाविष्कृताशेष गुणकर्मोदयो मुनिं सव्रीड इवं तं सम्राट् उपारतमुवाचः। मनुरुवाच ब्रह्मासृजत्स्वमुखतो युष्मानात्मपरीप्सयाम् छन्दोमयस्तपो विद्या योगयुक्ता नलम्बडान् तत्राणाय सृजास्मन्दो सहस्रोत्सः सहस्रपात् हृदयं तस्य हि ब्रह्म क्षत्रमङ्गं प्रचक्षते अदो ह्यन्योन्यमात्मानं ब्रह्म क्षत्रं च रक्षतः रक्षति स्माव्ययो देवः स यः सदः सदात्मकः तव सन्दर्शनादेव छिन्ना मे सर्वसंशयाः यत्स्वयं भगवान् प्रीत्या धर्ममाकरिरक्षिहुचोः दीक्षा मे भगवान् दृष्टो दुर्दशो योत्कृतात्मनां दृष्ट्या पादरजस्पृष्टं शीर्ष्णा मे भवदः शिवं दिष्ट्या त्वयानुशिष्टोऽहं कृतश्चानुग्रहो महान् अपावृतैकर्णरन्ध्रैः जुष्टादिष्ट्यो शक्तिर्गिरः स भवान् दुहितृस्नेह परिक्लिष्टात्मनो मम श्रोतुमर्हसि दीनस्य श्राविदं कृपया मुने प्रियव्रतोतानपदोः स्वसेयं दुहिता मम अन्विच्छति पदिं युक्तं वयशीलगुणादिभिः यदा तु भवदः शील श्रुतरूपवयो गुणान् अशृणो नारदाद्वेष त्वय्यासीत् कृतनिश्चया तत्प्रीतिश्च द्विजाग्रे मम श्रद्धयोपकृतां मया सर्वात्मनानुरूपां ते गृहमेदिषु कर्मसु उद्यतस्य हि कामस्य प्रतिवादो न शस्यते अपि निर्मुक्तसङ्गस्य कामरक्तस्य किं पुनः य उद्यतमनादृत्य कीनाशमभियाचते क्षीयते तद्यशस्वीतं मानश्चावज्ञया हतः अहं त्वाशृणवं विद्वन् विवाहार्थं समुद्यतम् अधस्त्वमुपकुर्वाणः प्रतां अप्रप्ता च तवात्मजाम् आवयोरनुरूपोऽस वाद्यो वैवाहिको विधिः कामसभूया नरदेवते स्याः पुत्र्या समात्माय विधौ प्रतीतः क एव ते तनयां नाद्रिदेद स्वयैव कान्त्या क्षपतिमिव श्रियम् यां हर्म्य पृष्ठे क्वणदं कृशोभां विक्रीडदिं कन्दुबिह्वलाक्षीं विश्वावसुर्न्यपतत् स्वाद्विमानाद् विलोक्य सम्मोहविमूढचेताः तां प्रार्थयन्तीं ललनाललामाम् असेवित श्रीचरणैरदृष्टां वत्सामनोरुचपदस्वसारं को नानुमन्येद बुधोऽभियादाम् अदो भजिष्ये समयेन साध्वीं यावतेजो बृदयादात्मनो मे अदो धर्मान् पारमहंस्य मुख्यान् शुक्लप्रोक्तान् बहुमन्ये विहिंस्रान् यदो भविद्विश्वमिदं विचित्रं संस्थास्यते यत्र च वावतिष्ठते प्रजापतीनां पदिरेश मह्यं परं प्रमाणं भगवाननन्दः मैत्रेय उवाच स उग्रधन्वनिद्यदेव भवाशे आसीचत्तुष्णीमरविन्दनाभं धियोपगृह्णन् स्मितशोभितेन मुखेन चेदोलुलुभे देवहूत्याः सोऽनुज्ञाता व्यवसिदं महिष्या दुःखितो स्फुटं तस्मै गुणगणाढ्याय ददौ तुल्यां प्रकर्षितः शतरूपा महाराज्ञी पारिबर्हान् महाधनान् दम्पत्योपर्यदात् प्रीत्या भूषावासपरिच्छदान् प्रत्तां दुहितरं सम्राट् सदृक्षाय गदव्यदः उपगुह्य च बाहुभ्याम् औत्कण्ठ्योन्मदिताशयः अशक्नुवंस्तद्विरहं मुञ्जन् बाष्पकलां मुहुः आसिञ्चदं भवत्सेदि नेत्रोदैर्दुहिदुःशिखाः आमन्त्र्यतं मुनिवरम् अनुज्ञातसहानुगः प्रदस्थेरदमाहृह्य सभार्य स्वपुरं नृपः
उभयो ऋषिकुल्यायां सरस्वत्यासुरोधसोः ऋषीणामुपशान्तानां पश्यन्नाश्रमसम्पदः तमायान्तमभिप्रेत्य ब्रह्मावर्तात् प्रजापतिं गीतसंस्तुतिवादित्रैः प्रत्युदीयुप्रकर्षिताः बर्हिष्मती नाम पुरी सर्वसम्पत्समन्विता न्यपतन्यत्र रोमाणि यज्ञसाङ्ग्यं विधुन्वतः कुशाकाशास्त एवासन् शश्वद्दरिदवर्चसः ऋषयो यै पराभाव्य यज्ञघ्नान् यज्ञमीजिरे कुशकाशमयं बर्हिर्आस्तीर्य भगवान् मनुः अजयद्यज्ञपूरुषं लब्ध्वा स्थानं यदो भुवं बर्हिष्मदीं नाम विभुर्यां निर्विश्य समावसत् तस्यां प्रविष्टो भवनं तापत्रय विनाशनं स भार्यः स प्रजाकामन् बुभुज्जेन्याभिरोददक सङ्गीयमानसत्कीर्ति सस्त्रीभिः सुरगायकैः प्रत्युषेष्वनुबद्धेन हृदा शृण्वन् हरे कथाका निष्णादं योगमायासु मुनिं स्वायम्भुवं मनुं यदा भ्रंशसिधुं भोगा न शेकुर्भगवत्परम् अयादयामास्तस्यासन् यामा स्वान्तरयापनाः शृण्वदो ध्यायदो विष्णो कुर्वदो ब्रुवदः कदाः स एवं स्वान्तरं निन्ये युगानामेकस्पदिकं वासुदेवप्रसङ्गेन परिभूतगतित्रयः शारीरा मानसा दिव्या वैयासे ये च मानुषाः भौतिकाश्च कथं क्लेश बाधन्ते हरिसंश्रयं यपृष्टो मुनिभिः प्राक धर्मा नानाविधान् शुभान् नृणां वर्णाश्रमाणां च सर्वभूतहितः सदा एतत्त आदिराजस्य मनोश्चरितमद्भुतं वर्णितं वर्णनीयस्य तदपत्योदयं शृणु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे द्वाविंशतितमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरु भगवन् नमस्ते।